वेलकम टू ईपीजी पाठशाला। जय रामकृष्णः इति मम नामधेयम्। तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति ईपीजी पाठशालायाः पाठ्यक्रमम् आश्रित्य महाभाष्ये नवाह्निके पस्पशान्निकं मया पाठ्यमानं वर्तते। तत्र कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति शङ्कायां रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति पञ्चमुख्यप्रयोजनानि प्रोक्तानि। तदनन्तरं ते सुराः इत्यारभ्य त्रयोदश आनुषङ्गिकानि प्रयोजनानि च प्रोक्तानि। तेषु प्रयोजनेषु अद्यतनपाठे नवमं प्रयोजनम् उतत्वः, दशमं सक्तुमिव, एकादशं सारस्वतीं, द्वादशं दशम्यां पुत्रस्य इति चत्वारि आनुषङ्गिकानि प्रयोजनानि समाश्रित्य पाठः प्रचलिष्यति। शब्दानुशासनस्य आनुषङ्गिकप्रयोजनानि प्रोक्तानि यथा ते सुराः, दुष्टशब्दः, यदधीतं, यस्तु प्रयुङ्क्ते, अविद्वांसः विभक्तिं कुर्वन्ति, यो वा इमां, चत्वारि, उतत्वः, सक्तुमिव, सारस्वतीं, दशम्यां पुत्रस्य, सुदेवो असि वरुणा इति। एतावत्पर्यन्तं ते सुराः इत्यारभ्य चत्वारि शृङ्ग इति यावत् अष्टौ प्रयोजनानि पूर्वतनेषु पाठेषु विचारितानि। एतेषाम् अष्टानां प्रयोजनानां विचारणात् परं सम्प्रति चतुर्णां प्रयोजनानां विषये विचारः क्रियते इति। तत्र नवमं प्रयोजनं भवति उतत्वः इति। उतत्वः पश्यन् न शृणोत्येनाम्, उतत्वः पश्यन् न ददर्श वाचम्, उतत्वः शृण्वन् न शृणोत्येनाम्, उतो त्वस्मै तन्वं विसस्रे जायेव पत्ये उशती सुवासाः इति अस्य प्रयोजनस्य स्वरूपम्। इतः पूर्वतनेषु प्रयोजनेष्वपि एवमेव अस्माभिः पठितं यथा एकैकं मन्त्रं स्वीकृत्य तत्तन्मन्त्रे आद्यं पदं यद्वर्तते तदेव स्वीकृत्य प्रयोजनत्वेन वर्ण्यते। यथा सम्प्रति उतत्वः पश्यन् न ददर्शवाचम् इति वर्तते। प्रयोजनं किम् इत्युक्ते उतत्वः इति नाम एकदेशस्य आश्रयणेन उच्यते। ऋग्वेदे अयं मन्त्रः श्रूयते देवताप्रसादजनकं व्याकरणाध्ययनम् इति अस्य मन्त्रस्य सारः। भिन्नार्थका अन्यतर एकस्त्वोऽन्येतरावपि इति कोशः। एतत् कोशप्रामाण्येन उतत्वः इत्यत्र यः त्वा इति शब्दः श्रूयते अयं शब्दः अन्यः इत्यर्थबोधकः। अनन्तरं तत्र उता इति वर्तते। उताप्यर्थविकल्पयोः इति कोशः। उत शब्दः अप्यर्थकः एवं विकल्पार्थकश्च इति उत शब्दस्य अर्थद्वयं वर्तते। एवं स्थिते अप्यर्थः इत्युक्ते अपि शब्दस्य पुनः अर्थद्वयं वर्तते। यथा समुच्चयः इत्येकः अर्थः, प्रश्नः इत्यपरः अर्थः। तर्हि उतत्वः इत्यत्र उत शब्दः अप्यर्थकः इत्युक्तम्। अपि शब्दस्य द्वौ अर्थौ स्तः। तयोः अर्थयोर्मध्ये प्रकृते कः अर्थः स्वीकर्तव्यः इति चेत् प्रकृते तु उत शब्दस्य
समुच्चयः इत्यर्थः। अध्येतॄणां रीतिः अत्र वर्णिता। नाम व्याकरणाध्येतारः कथं भवन्ति, ते तदध्ययनेन तेषां प्रयोजनं कथम् इति। अत्र इदमुच्यते मनुष्याः सर्वेपि समानपृष्ठाः, समानोदराः, समानपाणिपादाश्च भवन्ति। एवं एते सर्वेपि समानतया अधीयानाश्च भवन्ति, किन्तु एतेषां मध्ये त्वः नाम एकः वाचम् इत्युक्ते वाणीं पश्यन् अपि इत्युक्ते सुष्ठु अभ्यस्यन्यपि नाम तीक्ष्णबुद्धिरपि न पश्यति न जानाति। कुतः? अर्थस्य अनभिज्ञानात्। नाम सर्वेपि छात्राः सन्ति इतः पूर्वमुक्तया रीत्या तेषां पृष्ठोदर पाणिपादादिकं सर्वं तत्र समानतया दृश्यते, किन्तु एकः तीक्ष्णबुद्धिरपि न पश्यति न जानाति। कुतः इत्युक्ते अर्थस्य न विजानाति इति। एवं स्थिते उतत्वः पश्यन् न ददर्श वाचम् इति। पश्यन् न ददर्श नाम एकस्यैव कर्तुः इदं क्रियाद्वयम्। एका तु दर्शनक्रिया, सत्य उभयत्रापि दर्शनक्रिया, किन्तु पश्यन् न ददर्श इति। पश्यन् इति शत्रन्तः वर्तमानकालिकः शब्दः, ददर्श इति तु भूतकालिकः शब्दः। कथमनयोः समानार्थबोधकत्वम् अत्र इति चेत् अत्र समाधानम् उक्तं। न ददर्श इत्यस्य न पश्यति इति व्याख्यानं। वस्तुतः मन्त्रे तु उतत्वः पश्यन् न ददर्श वाचम् इति तत्र ददर्श इति मन्त्रे श्रूयते। भाष्यकाराणां व्याख्याने तु न ददर्श इति स्वीकृत्य न पश्यति इति। कथं भूतकालिकस्य शब्दस्य वर्तमानकालिकत्वेन व्याख्यानम् इति चेत् अत्रैव समाधानं। छन्दसि लुङ् लङ् लिटः इत्येकं सूत्रम्। अनेन सूत्रेण वर्तमाने अर्थे अत्र लिट् प्रत्ययः विधीयते, छान्दसोऽयं प्रयोगः। वस्तुतः लोकेपि एतादृशप्रयोगाः लक्ष्यन्ते। कथम् इत्युक्ते माघकाव्ये आरम्भे एव श्लोके वसन् ददर्श इति वर्तते। एवं वसन् इत्युक्ते वर्तमानकालिकः वसनकर्ता श्रीकृष्णः, ददर्श इत्युक्ते भूतकालिकं दर्शनं प्राप्तवान्। कथमिदम् इति चेत् तत्र उक्तं धातुसम्बन्धे प्रत्ययाः इति सूत्रं समाश्रित्य यस्मिन् काले ये प्रत्ययाः विहिताः ते प्रत्ययः अन्यस्मिन् कालेऽपि भवन्ति इति। तद्रीत्या अत्र वसन् ददर्श इत्यत्रापि एवमेव समन्वयः कृतः भवतु। तत्र पुनः शङ्का याति, तर्हि वसन् इति वर्तमानकालिकः प्रयोगः, ददर्श इति भूतकालिकः प्रयोगः। इदानीं द्वयोः एकार्थकत्वं स्वीकृत्य भूतकालिकत्वं वक्तव्यं वा नाम धातुसम्बन्धे प्रत्यय सूत्रानुसारेण, अथवा द्वयोरपि वर्तमानकालिकत्वं वा स्वीकर्तव्यम् इति शङ्कायां तत्र उक्तं तिङन्तोपात्ता या क्रिया सा प्रधानक्रिया भवति इति हेतोः तदनुरोधेन वसन् इति वर्तमानकालः यः वर्तते तस्यापि भूतकालिकत्वेन विपरिणामः कर्तव्यः इत्यादयः अंशाः तत्र प्रोक्ताः धातुसम्बन्धे प्रत्ययाः इति। किन्तु तत्तु लौकिकव्याकरणसम्बद्धं सूत्रं। प्रकृते उतत्वः पश्यन् न ददर्श वाचं न ददर्श इत्यत्र तु वैदिकः प्रयोग इति हेतोः अत्र अनेन सूत्रेण अर्थात् छन्दसि लुङ् लङ् लिटः इति सूत्रेण वर्तमाने अर्थे लट् लकारः
लिट् लकारः विहितः इति जातम्। अनन्तरम् उत त्वः पश्यन् न ददर्श वाचम् उत त्वः शृण्वन् उत त्वः त्वः इत्युक्ते पूर्वोक्तरीत्या एकः शृण्वन् अपि नाम एनां वाचं शृण्वन्नपि न शृणोति यो हि सम्यक् अर्थम् अवबुध्यते तेनैव सा सम्यक् श्रुता भवति। अनया रीत्या एकः पश्यन् अपि न ददर्श अन्यः शृण्वन् अपि न शृणोति वाणीम् इति अस्मिन् मन्त्रे पूर्वार्धेन अविदुषः निन्दा कृता नाम अवैयाकरणस्य निन्दा कृता। उत्तरार्धं तु विद्वांसम् अर्थात् व्याकरणं स्तौति। यथा उतो त्वस्मै तन्वं विसस्रे जायेव पत्ये उशती सुवासाः इति। उतो त्वस्मै अर्थात् कस्मैचित् वैयाकरणाय तन्वं नाम तनुम् इत्यर्थः। स्त्रियां मूर्तिस्तनुस्तनुः इत्यमरकोशः। मूर्तिः तनुः तनूः इत्येवं समानार्थकाः शब्दाः। अत्र तनु इति उकारान्तस्त्रीलिङ्गप्रातिपदिकादौ द्वितीया विभक्तेकवचने सोजसमोट् इत्यादिना सूत्रेण अम् प्रत्यये कृते तनु अम् इत्यवस्थायां शंभु अम् इत्यत्र यथा अमिपूर्व सूत्रेण पूर्वरूपं कृतम् अथवा धेनु अम् इत्यत्र यथा पूर्वरूपं कृतं तद्रीत्या अत्रापि पूर्वरूपं प्राप्तं। किन्तु वा छन्दसि इति सूत्रेण तत्पूर्वरूपं वैकल्पिकमिति हेतोः अत्र न प्रवर्तते। यदा न प्रवर्तते इको यणचि इति सूत्रेण उकारस्य स्थाने यणादेशे वकारे तन्वम् इति भवति। तन्वं विसस्रे इति। अत्र पुनः शङ्कायाते भोः अत्र पूर्वसूत्रं वाछन्दसि इति उत्तरसूत्रद्वयेपि इदं वाक्यभेदेन सम्बध्यते। वस्तुतः अमिपूर्वः इति सूत्रादनन्तरं वाछन्दसि इति सूत्रं नास्ति। किं तर्हि वाछन्दसि इति सूत्रानन्तरम् अमिपूर्वः इति वर्तते। तर्हि कथम् इत्युक्ते उत्तरसूत्रद्वयेपि वाक्यभेदेन इदं सूत्रं सम्बध्यते। तेन अकः अमिपरे पूर्वरूपं वा स्यात् इति पूर्वरूपविषये। एवं द्वितीयः अंशः सम्प्रसारणाच्च इति सूत्रेण यत् पूर्वरूपं कृतं तदपि विकल्पेन भवति इति। सम्प्रति सम्प्रसारणस्य उदाहरणं भवति इज्यमानः यज्यमानः इति। वस्तुतः यजधातोः लटि शानजादेशे कर्मणि यकि यकारस्य नाम यजधातोः यकारस्य सम्प्रसारणे कृते इकारे कृते इज्यमानः इत्येव भवेत्। किन्तु तस्यापि सम्प्रसारणस्य वैकल्पिकत्वेन तदभावे क्वचित् यज्यमानः इत्यपि श्रूयते। नंबर 8 तथा च तन्वं नाम तनुं नाम शरीरम् इत्यर्थः। विसस्रे नाम विवृणोति अर्थात् प्रकाशयति। अर्थस्य सम्यक् प्रकाशनं नाम सम्यक् ज्ञानम्। अर्थः सर्वदापि वाचः शरीरं भवति। एवं स्थिते विसस्रे इत्यत्रापि छन्दसि लुङ् लङ् लिटः इति सूत्रेण वर्तमाने लिट् धात्वर्थानां सम्बन्धे सर्वकालेपि एते लकाराः वा स्युः इति तत्सूत्रार्थः पूर्वं वर्णितः। एवं स्थिते तन्वं विसस्रे इत्यत्र वि इत्युपसर्गपूर्वक सृधातुः वर्तते। सृधातुश्च गत्यर्थकः। किन्तु सम्प्रति विसस्रे इत्युक्ते प्रकाशने अर्थे अयं विपूर्वक सृधातुः प्रयुक्तः। कथमिदं भवति? यतोहि धातुपाठे यः धातुः पठितः सृधातुः तदर्थः अन्यः। प्रकृते अस्मिन् मन्त्रे स्वीक्रियमाणस्य अर्थः अन्यः। कथमिदम् इति शङ्कायां धातूनाम् अनेकार्थत्वात् इति समाहितम्। एतद्विषये पूर्वं बहुवारम् आगतं।
धातोमनेकार्थत्वं सप्रमाण अस्माभिः प्रदर्शितञ्च। अत्र उपमायुक्तया उत्तमया वाचा अन्त्येन पादेन अर्थज्ञस्य वैयाकरणस्य प्रशंसा कृता यथा जायेव पत्ये उशती सुवासाः इति। जाया अर्थात पत्नी यथा विवृत सर्वांगवयवा भूत्वा उशती इत्युक्ते कामयमाना। अत्र उशती इत्यत्र वशकान्तौ इति धातोः लटि शत्रादेशे संप्रसारणे ग्रहिज्येत्या संप्रसारणे च उशती इति भवति। एतत् उशती इत्युक्ते कामयमाना। कस्मै कामयमाना इत्युक्ते पत्ये भर्त्रे प्रेम्णा आत्मानं दर्शयति। कदा इत्युक्ते यदा सुवासाः इत्युक्तं। सुवासाः इत्युक्ते नीरजस्का ऋतुकालेषु तदानीमेव पत्नी अतितमां पुरुषं कामयते। तदैव च सः पुरुषः तां पत्नीं यथावत् पश्यति तस्याः वचनं शृणोति च। कालान्तरे तु इत्युक्ते यदा नीरज सुवासाः न भवति तदानीं तु घनपटेन प्रावृत शरीरां तां पत्नी तथा न पश्यति, तस्याः वचनं न शृणोति च। अतः यः कोऽपि पतिः पत्न्याः वचनं कदा शृणोति इत्युक्ते यदा सा सुवासाः भवति तदानीमेव समग्रतया तां पत्नीं पश्यति, तस्याः वचनं शृणोति च। एवमेव वैयाकरणोऽपि एनां वाचं यथावत् शृणोति इत्यर्थः। तेन सन्तुष्टा सा वाक् वाग्विदे इत्युक्ते वैयाकरणाय स्वम् आत्मानं प्रकाशयति। तदा सः इत्युक्ते वैयाकरणः एनां वाचं पदशः इत्युक्ते प्रकृति प्रत्यय विभागेन विगृह्य पश्यति शृणोति च। अतः वाक् आत्मानं नः इत्युक्ते अस्मान् विवृणयात् इति संकल्प्य व्याकरणशास्त्रम् अध्येतव्यम् इति अस्य मन्त्रस्य आशयः। अयमर्थः भाष्यकृता वर्णितः यथा अपि खल्वेकः पश्यन् न पश्यति, अपि खल्वेकः शृण्वन् न शृणोत्येनाम् इति अविद्वांसम् आह अर्धम् इत्युक्ते पूर्वार्धम् अविद्वांसम् आह। अनन्तरम् उतो त्वस्मै तन्वं विसस्रे इत्युक्ते तनुं विवृणुते। जायेव पत्ये उशती सुवासाः तद्यथा जाया इव पत्न्ये कामयमाना सुवासाः स्वम् आत्मानं विवृणुते एवं वाक् वाग्विदे स्वात्मानं विवृणुते। अतः वाक् नो विवृणयात् आत्मानम् इत्यध्येयं व्याकरणम् इति। नो इत्युक्ते अस्मान् इत्यर्थः। इत्थं शब्दानुशासनस्य आनुषङ्गिकप्रयोजनेषु उतत्वः इत्याख्यं नवमं प्रयोजनं विचारितम्। अनन्तरं दशमं प्रयोजनं भवति सक्तुमिव इति। सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्रा सखाय सख्यानि जानते भद्रेषां लक्ष्मीर्निहिताधिवाचि। व्याकरणाध्ययनं नाम मोक्षप्रदायकं भवति इति प्रतिपादयति अयं मन्त्रः। अत्र सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत इति वर्तते। यत्र इत्युक्ते व्याकरणे ये धीराः इत्युक्ते ध्यानवन्तः वैयाकरणाः तित उना सक्तुमिव ध्यानयुक्त मनसा
तत्करण ज्ञानेन वाचम अक्रत अक्रत इत्युक्ते अकृशत अर्थात असाधु शब्देभ्यः विविक्तां कृतवन्तः वाणीं ते तत्कारणेन तेन ते वैयाकरणाः तेन कारणेन शुद्धचित्ताः भवन्ति। अत्र अत्र सखायः अत्र इत्युक्ते ब्रह्म प्रतिपादके शब्दे शब्दार्थयोः अभेदबुद्ध्या सखायः इत्युक्ते समानख्यातयः अर्थात् समानज्ञानाः तच्छब्दे ब्रह्मैकत्वज्ञानवन्तः तेनैव दृष्टान्तेन सर्वपदार्थेषु ब्रह्मनिरूपितभेदज्ञानवन्तः अभेदज्ञानवन्तः सख्यानि इत्युक्ते सायुज्यानि जानते अर्थात् प्राप्नुवन्ति। यतः येषां धीराणाम् अर्थात् वैयाकरणानां वाची वाण्यां भद्रा लक्ष्मीः इत्युक्ते शुभा लक्ष्मीः स्वप्रकाश ब्रह्मरूपा लक्ष्मीः अधि इत्युक्ते अधिकं निहिता अर्थात् स्थिता भवति इति स्थूलतः अस्य मंत्रस्य अर्थः। सम्प्रति विवरणात्मकं किञ्चित् व्याख्यायते। सक्तुम् इति वर्तते सक्तुमिव सक्तुं शच समवाये इति धातुः तस्मात् धातोः सच्यते अर्थात् समवायः क्रियते इत्यर्थे सितनि गमि मसि सच्य विधाय कृषिभ्यस्तुन् इत्युणादि सूत्रेण सच धातोः तुन् प्रत्ययः क्रियते। सचु तुन् नकार संबंधलोपे चोक इति सूत्रेण चकारस्थन कुत्वे ककारे सकृत् सक्तु इति शब्दः निष्पद्यते। सक्तुर्नाम किमित्युक्ते भृष्टयवादि चूर्णः इति। प्रकृते अस्य अर्थः न वस्तुतः सक्त शब्दस्य सः अर्थः अस्ति। प्रकृते मंत्रे तु सक्त शब्दस्य अर्थः भवति दुर्धावः अर्थात् दुष्योध्यः इत्यर्थः। अथवा सक्त शब्दः अन्यथा निष्पादितः यथा कसगतौ इति धातोः तुन् प्रत्यये पुरुषोदरादीन् यथोपदिष्टम् इति सूत्रेण कस इत्यत्र वर्णव्यत्यय नाम सक तु सक्तु नाम विकसितः इत्यर्थः। पुनः अत्रापि शङ्का आयाति कस धातोः गतिः इत्यर्थः अत्र तु विकसितः इत्यर्थः कथम् इत्युक्ते धातूनाम् अनेकार्थत्वात् इति पूर्वोक्तमेव समाधानम्। तित उ इति शब्दः अत्र श्रूयते। तन्यन्ते भृष्टयवाः अस्मिन् इत्यर्थे तनु विस्तारे इत्यस्मात् धातोः तनोतेर्ड उः सन्वच्च इत्युणादि सूत्रं तेन सूत्रेण तन धातोः ड प्रत्ययो भवति। सन्वद्भावः इत्युक्ते ड प्रत्ययस्य नाम सन् प्रत्यये यथा कार्याणि भवन्ति डत् प्रत्यये परेपि तानि कार्याणि भवन्ति इत्युक्ते सन् प्रत्यये परे सन् सूत्रेण द्वित्वमुक्तं तदत्रापि भवति। तेन तन तन अ ड इत्यत्र डकार संबंधलोपे तन तन अ हलादिशेषः तनु संयतः इति सूत्रेण अभ्यासकारसित्वं ति तन अ दित्व सामर्थ्याद् अभस्यात् उ इति भवति। चालिनीत्यत उःपमान् इति कोशः। अतः तित उः नाम चालनी इत्यर्थः। एवं स्थिते वस्तुतः तित उ इति शब्दः इतः पूर्वमुक्तया रीत्या चालनी ततोःपमान् इति कोशप्रामाण्येन पुंलिङ्गे प्रयोक्तव्यः। किन्तु अत्र तु नपुंसकलिङ्गे प्रयोगः कृतः। अत्र भाष्यकार प्रयोगात् एवं रीत्या क्लेबे इति। इत्थं निष्पन्नम् इदं रूपं परिपवनम् इत्युक्ते परिशोधनकरणार्थकं नाम परिशोधने यत् साधनं तदर्थबोधकं भवति यत्र त्यतौ इति शब्दः। ततवत् इति वर्तते। ततवत् नाम विस्तारयुक्त वस्त्वर्थकं भवति। विसृतं विस्तृतं ततम् इत्यमरकोशः। तुन्नवद्वा अथवा बहुच्छिद्रयुक्त वस्त्वर्थकमिदं रूपम्
तुन्नवत् इत्युक्ते तुदौ व्यथने इति धातोः क्तप्रत्यये तुदुत हृदाभ्यान्निष्ठातो पूर्वसुधः इति सूत्रेण दकारस्य स्थाने नकारादेशे कृते तुन न तुन्न तुन्नवत् इति। धीराः वैयाकरणाः वाचम् अकरत अकृत इत्युक्ते अकृशत इत्युक्ते अपशब्देभ्यः विविक्तां वाचं शुद्धां कृतवन्तः। तत्कारणेन शुद्धचित्ताः ते वैयाकरणाः अत्र इत्युक्ते अत्र इत्यर्थः। दीर्घः कथम् इत्युक्ते रुचि तु नु घ छु तं कुत्रोरुष्यमाणाम् इति सूत्रेण अत्र इत्यत्र अन्ते यः अकारः वर्तते तस्य अकारस्य अनेन सूत्रेण दीर्घः क्रियते। अत्र नाम कुत्र इति चेत् व्याकरण प्रतिपाद्य ब्रह्म प्रतिपादके शब्दे इत्यर्थः। सखायः इत्युक्ते समानख्यातयः भेदज्ञानं यदा निवृत्तं तदानीं सर्वम् एकमेव इति ते मन्यन्ते वैयाकरणः। अत एव ते सख्यानि इत्युक्ते सायुज्यानि। तच्च सायुज्यं कीदृशम् इति प्रश्ने समाधानमुक्तं य एष दुर्गो मार्गः इति। नाम दुर्गमार्गप्राप्यं सायुज्यम् इति। एकगम्यः निर्विकल्पकज्ञानेनैव प्राप्तुं शक्यः अत एव दुर्गमत्वं। वाचि इत्युक्ते वेदाख्ये ब्रह्मणि या लक्ष्मीः इत्युक्ते अत्र सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिषु वेदान्तवचनेषु परमार्थब्रह्ममात्रविषय अखण्डार्थरूपा सा लक्ष्मीः। येषाम् इत्युक्ते वैयाकरणानां वाचि स्थिता भवति लक्षणात् भासनात् परिवृढा इत्युक्ते अज्ञाननिवर्तने सा समर्था भवति इति। स्थूलतः अयमर्थः अत्र वक्तुं शक्यते। ये शास्त्रतः ये इत्युक्ते ये वैयाकरणः शास्त्रतः प्रकृतिप्रत्ययविभागेन साधुशब्दान् ज्ञात्वा शास्त्रार्थज्ञानवन्तः मानसज्ञानेन असाधुशब्देभ्यः वाचं पृथक् कृतवन्तः ते तद्ज्ञानपूर्वकैः साधुशब्दप्रयोगैः शुद्धान्तःकरणाः। अत्र यः एषः दुर्गः मार्गः ब्रह्मरूपः तत्र आत्मना सह समानख्यातयः इत्युक्ते समानख्यातः इत्युक्ते त्यक्तभेदभावनाः सख्यानि सायुज्यानि प्राप्नुवन्ति। कुतः इत्युक्ते यतः एतेषां वाचि इत्युक्ते वेदाख्ये ब्रह्मणि सर्वभासक ब्रह्मरूपा सा लक्ष्मीः अधि इत्युक्ते अधिकं निहिता भवति। सूक्ष्मतः विचारे सः शब्दः न ब्रह्मातिरिक्तः किन्तु ब्रह्मैव। एवं सर्वेषु शब्देषु ब्रह्मबुद्धौ जातायां तेनैव दृष्टान्तेन सर्वेषु अर्थेषु च वैयाकरणानां ब्रह्मबुद्धिर्भवति। अत्र सक्तुः इत्यत्र सचते भाष्यकारैः एवं व्याख्यातं सचतेः दुर्धावो भवति कसतेर्वा विपरीताद् विकसितो भवति तित उ परिपवनं भवति ततवद्वा तुन्नवद्वा धीराः ध्यानवन्तः मनसा प्रज्ञानेन वाचं अकर्त अकृशत। अत्र सखायः सख्यानि जानते अत्र सखायः सन्तः सख्यानि जानते सायुज्यानि जानते। क्वा नाम एताः सर्वाः भाष्यपङ्क्तयः। य एष दुर्गो मार्गः एकगम्यः वाग्विषयः के पुनस्ते वैयाकरणाः। कुतः एतत् वैयाकरणाः एव कथं ब्रह्म प्राप्नुवन्ति इत्युक्ते भद्रेषां लक्ष्मीर्निहिताधिवाचि येषां वैयाकरणानां वाचि भद्रा लक्ष्मीः निहिता भवति। लक्ष्मीर्लक्षणात् भासनात् परिवृढा भवति। अनया रीत्या ते सुराः इत्यारभ्य विचारितेषु आनुषङ्गिकेषु त्रयोदशु प्रयोजनेषु
दशमं प्रयोजनं सक्तुमिव इत्याख्यम् एतावता विचारितम्। अत्र किञ्चित् निवेदनीयमस्ति। शब्दानुशासनस्य आनुषङ्गिकप्रयोजनप्रतिपादनावसरे चत्वारः मन्त्राः स्वीकृताः। के इत्युक्ते चत्वारि शृङ्गा त्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरोरवीति महोदेवो मर्त्यान् आविवेश। एवं चत्वारि वाक् परमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहा त्रीणि निहिता नेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति। एवं तृतीयः मन्त्रः उतत्वः पश्यन् न ददर्श वाचम् उतत्वः शृण्वन् न शृणोत्येनाम् उतो त्वस्मै तन्वं विशस्रे जायेयोपत्ये उशती सुवासा। एवं चतुर्थः मन्त्रः इतः पूर्वमुक्तः सक्तुमिव तित उना पुनन्तो यत्र धीरा मनसा वाचमकृत अत्रा सखाय सख्यानि जानते भद्रेशा लक्ष्मीर्निहिताधिवाची। इत्येते चत्वारोऽपि मन्त्राः वस्तुतः वेदे अज्ञाधानादौ विनियुक्ताः, किन्तु भाष्य प्रामाण्यात् शब्दानुशासनात् अध्ययन प्रयोजन प्रतिपादकाः अपि एते मन्त्राः भवन्ति इति भगवता पतञ्जलिना सुष्ठुइदं वर्णितम्। उद्योतेऽपि सर्वमिदं सुस्पष्टं वर्तते। इदानीं शब्दानुशासनस्य आनुषङ्गिकप्रयोजनेषु एकादशं प्रयोजनं विचार्यते सारस्वतीम् इति। याज्ञिकाः पठन्ति आहिताग्निरपशब्दं प्रयुज्य प्रायश्चित्तीयां सारस्वतीम् इष्टिं निर्वपेत् इति। प्रायश्चित्तीया मा भूमा इत्यध्येयं व्याकरणं सारस्वतीम् इति भाष्यम्। अत्र याज्ञिकाः पठन्ति इत्यारब्धम्। यद्यपि पूर्वतने पाठे अयं विषयः आगतः, अथापि किञ्चित् स्मारयामि। याज्ञिकाः इत्युक्ते यज्ञकाण्डभवाः शब्दाः इत्यर्थः। यज्ञशब्दात् भवार्थे अध्यात्मादेष्ठैष्यते इति वार्तिकेन ठञ् प्रत्यये आदिवृद्धौ एकादेशे च याज्ञिकशब्दः निष्पद्यते। एतावत् याज्ञिकाः नाम यज्ञकाण्डभवाः वैदिकाः शब्दाः इत्यर्थः। अत्र शङ्का, वाक्यं कथमस्ति? याज्ञिकाः पठन्ति इति। याज्ञिकाः नाम कः अर्थः उक्तः? यज्ञकाण्डभवाः शब्दाः इति। शब्दाः नाम अचेतनाः। मनुष्याः देवदत्तादयः पठन्ति इत्युक्ते पठनकर्तृत्वं तेषां भवति, किन्तु शब्दानां पठनकर्तृत्वं कथं? याज्ञिकाः पठन्ति इत्युक्ते यज्ञकाण्डभवाः शब्दाः पठन्ति इति। शब्दानां कथं पठनक्रियायां कर्तृत्वम् इति शङ्का। तत्र समाधानम् उक्तं, यथा ऋषिः पठति इति प्रयोगः अस्ति। तत्र ऋषिर्नाम वेदः इत्यर्थः। वेदः इत्युक्ते शब्दात्मकः। अतः यथा ऋषिः पठति इत्यत्र अचेतनेऽपि शब्दे पठनकर्तृत्वं स्वीकृतं, तद्वत् प्रकृतेऽपि। एवमेव अन्यः कश्चन दृष्टान्तः शृणोत ग्रावाणः इति कश्चन प्रयोगः। अत्र ग्रावा इत्युक्ते पर्वतः इत्येकः अर्थः, पाषाणः इत्यपरो अर्थः। उभावपि अचेतनम्। शृणोत ग्रावाणः इत्युक्ते अत्र ग्रावाणम् उद्दिश्य श्रवणक्रिया बोध्यते। कथम् अचेतनानां ग्रावाणां तत्र श्रवणे कर्तृत्वम्? अतः अचेतनस्यापि अचेतनानामपि ग्रावाणां कर्तृत्वं तत्र अङ्गीकृतं, चेतनत्वम् आरोपितं। तद्वत् प्रकृतेऽपि इति। अत्र शृणोतग्रावाणः इत्यत्र प्रसङ्गात् किञ्चिदुच्यते। वस्तुतः शृणोतु शृणुतात् शृणुतां शृण्वन्तु शृणु शृणुतात् शृणुतं शृणुत
इति लोड् मध्यमपुरुष बहुवचने शृणुत इति भाव्यं, किन्तु प्रयोगः अस्ति शृणोत। कथमिदम् इति चेत् अत्र तप् तनप् तन थनाश्च इति सूत्रेण मध्यमपुरुष बहुवचने त इत्यस्य स्थाने तनप् आदेशः क्रियते, तेन इदं सिद्ध्यति इति। तद्वत् यज्ञकाण्डभवाः शब्दाः पठन्ति इत्यर्थः, एवञ्च चेतनत्वम् अत्र आरोपितम्। अनन्तरम् आहिताग्निः इति शब्दः प्रयुक्तः। आहितः इत्युक्ते स्थापितः अग्निः येन सह आहिताग्निः, अस्यैव अग्न्याहितः, साग्निकः, अग्निहोत्री इति च पर्यायशब्दाः सन्ति। श्रुतिविहित अग्निसंस्कारवान् इत्यर्थः आहिताग्निः इति शब्दस्य अयमर्थः। अत्र किञ्चिदुच्यते, अग्निहोत्रम् इति कश्चन यागविशेषः। इदम् अग्निहोत्रं द्विविधं भवति। कथम् इत्युक्ते माससाध्यं यावज्जीव साध्यञ्च इति। द्वितीये नाम यावज्जीवनसाध्ये अग्निहोत्रे यागे अयं विशेषः अस्ति, तदग्नौ यावज्जीवं प्रत्यहं प्रातः सायञ्च हवनं क्रियते, प्रातरपि सायमपि, किञ्च तदग्निना एव यागकर्तुः दाहः क्रियते इति अत्र विशेषः। एवं स्थिते अग्नयः त्रिविधाः भवन्ति। कथं? गार्हपत्यः, दाक्षिणाग्निः, आहवनीयः इति भेदात्। एतेषाम् आधानं नाम देशविशेषे तत्तन्मन्त्रैः स्थापनं, नाम अग्नेः अथवा अग्नीनां स्थापनं। तेषु अग्निषु पूर्वोक्तया रीत्या प्रातः सायञ्च अग्निहोत्रनामकः होमः कर्तव्यः। अग्नये होत्रं होमः यस्मिन् कर्मणि इति बहुव्रीहिः। अत्र यद्यपि अग्निहोत्रे यागे 10 द्रव्याणि सन्ति, किन्तु सम्प्रति लोके 3 एव द्रव्याणि विनियोज्यन्ते। यथा पयः, तण्डुलः, यवा गूर्वा, एतैरेव त्रिभिः सम्प्रति अग्निहोत्रयागः अनुष्ठीयते। एतावता किं जातम्? आहिताग्निः इत्युक्ते वैदिकेषु उत्कृष्टः भवति आहिताग्निर्नाम। तथात्वेपि नाम तस्य उत्कृष्टत्वेपि यदि सः अकस्मात् अपशब्दं प्रयुङ्क्ते चेत् तर्हि अवश्यम् अपशब्दप्रयोगस्य प्रायश्चित्तत्वेन सारस्वती इत्याख्याम् इष्टिम् अवश्यं समाचरेत् इति शास्त्रं ब्रूते। 31 सरस्वती देवता अस्याः इत्यर्थे सास्य देवता इति सूत्रेण सरस्वती इति शब्दात् अण् प्रत्यये आदिवृद्धिश्च, अनन्तरं टिड्ढाणे इत्यादि सूत्रेण स्त्रियाङ्गीपि सारस्वती इति भवति। अनन्तरं यजदेवपूजा संगतिकरण दानेषु इति धातोः स्त्रियां तिन् इति सूत्रेण तिन् प्रत्यये ककारणकारी रणबन्धलोपे यजति इत्यवस्थायां यकारस्य वचिस्वपि यजादीनां इति सूत्रेण संप्रसारणे सूत्रेण पूर्वरूपे इजुति व्रश्च भ्रश्च सृज मृज यज राज भ्राज चशां शः इति सूत्रेण जकारस्य स्थाने षत्वे इषति ष्टुनाष्टु इति सूत्रेण ष्टुत्वे इष्टि इति रूपं सिद्ध्यति। एतावता सारस्वतीम् इष्टिं निर्वपेत् इति। इष्टिर्नाम यागः इत्यर्थः। अनन्तरम् अपशब्दः इति आगतम्। अपशब्दः नाम असंस्कृतः शब्दः अपशब्दः नाम अशास्त्रीयः शब्दः इत्यर्थः।
यथा अमरकोशे उक्तम् अपभ्रंशोपशब्दः स्यात्, अपभ्रंशः इत्युक्तेव अपशब्दः इत्युक्तेव समानार्थकत्वम्। एवं स्थिते त एव शक्तिवैकल्यात् प्रमादालसतादिभिः अन्यथोच्चारिताः शब्दाः अपशब्दा इतीरिताः इति स्मृतिः। नाम वस्तुतः साधवस्ते शब्दाः, किन्तु शक्तिवैकल्यात् शक्तेः विकलता कारणेन, प्रमादेन कारणेन, अलसता कारणेन वा अन्यथा उच्चारिताः ते एव शब्दाः अपशब्दाः भवन्ति इति। त एव शक्तिवैकल्यात् प्रमादालसतादिभिः अन्यथोच्चारिताः शब्दाः अपशब्दा इतीरिताः। एवं स्थिते प्रायश्चित्तीया मा भूमा इति वर्तते। प्रायश्चित्ताय हिताः इत्यर्थे प्रायश्चित्त इति शब्दात् तस्मै हितम् इत्यधिकारे ऊर्ध्वाच्छः इति सूत्रेण छ प्रत्यये आयनेयी इत्यादि सूत्रेण छ इत्यस्य स्थाने ई आदेशे यस्य सूत्रेण अकारस्य लोपे च प्रायश्चित्तीय इति शब्दः निष्पद्यते। प्रायस्य इत्युक्ते पापस्य, चित्तं नाम विशोधनं यस्मात् इति बहुव्रीहि समासे प्रायश्चित्त शब्दः सिद्ध्यति। प्रायः पापं समुद्दिष्टं चित्तं तस्य विशोधनम् इति मनुस्मृतिः। एवं स्थिते प्रायचित्त इति शब्दद्वयम् अनयोः द्वयोः शब्दयोर्मध्ये विशिष्य चित्त इति शब्दे चकारात् प्राक् प्रायस्य चित्ति चित्तयोः इति सुडागमे कृते अर्थात् सकारे स्तोश्चुनाश्चु इति सूत्रेण स्थित्वेन शकारे च प्रायश्चित्त शब्दः निष्पद्यते। एवञ्च यः आहिताग्निः अपशब्दं प्रयुङ्क्ते सः तेन दोषेण प्राप्तस्य पापस्य प्रायश्चित्ताय सारस्वतीम् इष्टिम् आचरेत् इत्यर्थः। 34 कुतः ते अपशब्दः प्रयुक्तः? यद्यपि सः आहिताग्निः वैदिकेषु महान् भवति, तादृशेन महता कथम् अपशब्दः प्रयुक्तः इत्युक्ते व्याकरणाध्ययनाभावादेव। अत एव सारस्वती इष्ट्याचरणरूपं प्रायश्चित्तं तस्य आगतम्। वयमपि प्रायश्चित्तीयाः मा भूमा इत्येतदर्थं व्याकरणशास्त्रम् अस्माभिः अध्येतव्यम् इत्यर्थः। अनया रीत्या सारस्वतीम् इति 11 आनुषङ्गिकप्रयोजनं विचारितम्। अनन्तरम् आनुषङ्गिकप्रयोजनेषु 12 प्रयोजनं भवति दशम्यां पुत्रस्य इति। अत्र एवं भाष्यपङ्क्तयः याज्ञिकाः पठन्ति दशम्युत्तरकालं पुत्रस्य जातस्य नाम विदध्यात् घोषवदाद्यन्तरन्तस्थम् अवृद्धं त्रिपुरुषानूकमनरिप्रतिष्ठितं तद्धि प्रतिष्ठिततमं भवति। द्व्यक्षरं चतुरक्षरं वा नाम कुर्यात् न तद्धितम् इति न चान्तरेण व्याकरणं कृतस्तद्धितावाः शक्याः विज्ञातुं दशम्यां पुत्रस्य इति भाष्यम्। अत्रापि पूर्वत् याज्ञिकाः नाम यज्ञकाण्डभवाः शब्दाः इत्यर्थः। दशम्युत्तरकालम् इति वर्तते। दशम्याः उत्तरः दशम्युत्तरः। दशम्याः इत्युक्ते पञ्चमी। अत्र पञ्चमी भयेन इति सूत्रे भगवता भाष्यकृत पञ्चमी इति योगविभागः कृतः। अनेन योगविभागेन दशम्याः उत्तरः दशम्युत्तरः इति पञ्चमी तत्पुरुषसमासः सिद्ध्यति। ततः दशम्युत्तरः कालः यस्मिन् इति बहुव्रीहि समासः क्रियते। शिशोः
जननानन्तरं 10 दिनानि आशौचं भवति इति हेतोः 10युत्तरकालम् इत्युक्तम्। अर्थात् एकादशे दिवसे एकादशे अहनि इत्यर्थः। जातस्य इत्युक्ते उत्पन्नस्य पुत्रस्य नाम शिशोः नाम अर्थात् नामकरणं विदध्यात् कुर्यात् इति। अत्र नाम कीदृशं भवेत् इत्युक्ते तत्र भगवता भाष्यकृता उक्तं घोषवदाद्यन्तरन्धस्थम् इति। घोषवदादि इति समस्तपदम्। अत्र घोषवन्तः वर्णाः आदयः यस्मिन् इति घोषवदादि। सत्यं घोषवर्णाः नाम के इत्युक्ते एका कारिका श्रूयते यथा खयां यमः कयः कः पौ विसर्गश्चर एव च एते श्वासानुप्रदाना अघोषास्य वृण्णते कंठमन्येतु घोषास्य समृतानादभागिनः इति। एतां कारिकाम् आश्रित्य हश् प्रत्याहार बोध्याः वर्णाः ये भवन्ति तेषां वर्णानां घोषत्वेन व्यवहारः। ते च वर्णाः ह य व र ल ङ म ङ ण न झ भ घ ढ ध ज ब ग ड द इति वर्णाः ये भवन्ति एते एव घोषवर्णाः। एतेषु 20 वर्णेषु कोऽपि एकः वर्णः नाम्नः आदौ भवेत्। नाम यस्य शिशोः नामकरणं क्रियते तस्य नाम्नः आद्यक्षरम् एतेषु 20 एकं भवेत् इति। घोषवदादि इत्यस्य। अनन्तरम् अन्तरन्धस्थम् इति वर्तते। अन्तः इत्युक्ते मध्ये तिष्ठन्ति इति अन्तस्थाः यरलवाः। यरलवा अन्तस्थाः यस्मिन् इति बहुव्रीः। एतावत् किं जातं मध्ये अन्तस्थवर्णाः भवेयुः या रा ला व इति चतुर्णां वर्णानां मध्ये एकः भवेत् इति। नाम अन्त्यः वर्णः कः इति तत्र न निर्दिष्टम्। आदिः वर्णः घोषवर्णः भवेत्, मध्यः वर्णः अन्तस्थः भवेत् इति। अनन्तरं त्रिपुरुषानूकम् इत्युक्तं। त्रयाणां पुरुषाणां समाहारः त्रिपुरुषम्। अत्र सनपुंसकम् इति सूत्रेण नपुंसकत्वे प्राप्ते तदपवादतया द्विगोः इति सूत्रेण ङीप् प्रत्ययः प्राप्तः। किन्तु पात्राद्यन्तस्य न इति वार्तिकेन तत्र स्त्रीत्वस्य निषेधात् पुनः नपुंसकत्वे त्रिपुरुषम् इति सिद्ध्यति। ततः त्रिपुरुषम् अनुकायति इत्यर्थे त्रिपुरुष इत्युपपद पूर्वकात् अनु इत्युपसर्ग पूर्वकात् कै शब्दे इत्यस्मात् धातोः मूल विभुजादिभ्यो उपसंख्यानमित्या प्रत्ययः। काकार संबन्धलोपः। अनन्तरं कै इत्यत्र ऐकारस्य स्थाने आदेशोपदेश सूत्रेण आत्वं क्रियते। का आ आतोर्विड सूत्रेण का इत्यत्र आकारस्य लोपे त्रिपुरुषानुक आ त्रिपुरुषानुक। अनन्तरम् अत्र त्रिपुरुषानु इति उकारस्य दीर्घः श्रूयते। तत् कथमित्युक्ते अन्येषामपि दृश्यते इति सूत्रेण अनु इति उपसर्गे उकारस्य दीर्घः भवति। अनया रीत्या त्रिपुरुषानूकम् इति। नाम नामकरणे यः अधिकारी भवति पिता तस्य ये प्राचीनाः त्रयः पुरुषाः इत्युक्ते इदानीं यः नामकरणं कुरुते यजमानः तस्य ये पितृ पितामह प्रपितामहाः भवन्ति तेषु त्रिषु एकस्य नाम भवेत् इत्यर्थः। किञ्च नाम कीदृशं भवेत् इत्युक्ते अनरि इत्युक्ते न ना अना अना इत्युक्ते अमनुष्यः। तस्मिन् अनरि इत्युक्ते मनुष्य भिन्ने। तत् सः शब्दः कीदृशः भवेत् इत्युक्ते मनुष्यवाचकः न भवेत्।
अत्र स्युः पुमांसः पञ्चजनाः पुरुषाः पूरुषा नरः इति कोशवचनसारेण नृशब्दः मनुष्यपर्यायः अथवा अरिहि नाम शत्रुः न अरिहि अनरिः तस्मिन् शत्रुभिन्ने इत्युक्ते अत्र रिपौ वैरिसपत्नारिद्विषद्वेषणदुर्हृदः इत्येवम् अरिशब्दः शत्रुपर्यायः अतः नाम कीदृशं भवेत् इत्युक्ते मनुष्यवाचकं न भवेत् एवं शत्रुवाचकं च न भवेत् इत्यर्थः आगतः तथा च मनुष्यभिन्ने देवतादौ मित्रादौ वा प्रतिष्ठितं प्रसिद्धं नाम अर्थात् नामधेयं विदध्यात् कुर्यात् इत्यर्थः अत्र नाम आख्याख्येयविधानं च नामधेयं च नाम च इति एतादृशं नामकरणमेव प्रसिद्धतां भजते नाम एतादृशं शास्त्रोक्तं नामधेयं यस्य शिशोः भवति सः प्रतिष्ठितः भवति अनन्तरं द्व्यक्षरं चतुरक्षरं वा नाम कुर्यात् इति नाम कीदृशं भवेत् इत्युक्ते द्व्यक्षरम् अथवा चतुरक्षरं नाम द्वे अक्षरे यस्मिन् तद्व्यक्षरं बहुरिः एवमेव चत्वारि अक्षराणि यस्मिन् तत् चतुरक्षरम् अतः नामधेयं कीदृशं भवेत् इत्युक्ते अक्षरद्वययुतम् अथवा अक्षरचतुष्टययुक्तं वा भवेत् अनन्तरम् इतोपनियमः अस्ति कृतम् इत्युक्ते कृत् प्रत्ययान्तं नाम कुर्यात् न तद्धितं तद्धितान्तं नाम न कुर्यात् इति एवं स्थिते इदानीं सूक्ष्मतः वयं विलोकयामहे चेत् अत्र घोषवदादि इति वर्तते अन्तस्थम् इति वर्तते कृदन्तम् इति वर्तते तद्धितान्तं न कुर्यात् अतः एतानि सर्वाण्यपि पदानि व्याकरणशास्त्रसम्बद्धानि अतः व्याकरणशास्त्रस्य सुष्ठु अध्ययनं क्रियते चेदेव के घोषवर्णाः के अन्तस्थाः इत्येवं रीत्या अस्माकं ज्ञानं भवति इति हेतोः नामकरणे यजमानस्य नाम शिशोः नामकरणस्य यजमानस्य तदानीं योग्यता भवति सुष्ठु व्याकरणाध्ययनं करोति चेत् अतः व्याकरणाध्ययनं कर्तव्यम् इत्थं दशम्यां पुत्रस्य इति 12 प्रयोजनं विचारितम् एतावता शब्दानुशासनस्य आनुषङ्गिकप्रयोजनेषु 12 प्रयोजनानि विचारितानि इति शम्।